ॐ अष्टम पुष्पम्। ॐ अरुणां करुणातरङ्गिताक्षीं धृतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मयूखैः रहमित्येव विभावये भवानी। ॐ ऋषिर्वाच चण्डे च निहते दैत्ये मुण्डे च विनिपातिते बहुलेषु च सैन्येषु क्षयितेष्वसुरेश्वरः ततः कोपपराधेन चेताः शुम्भः प्रतापवान् उद्योगं सर्वसैन्यानां दैत्यानामादिदेशः अद्य सर्वबलैर्दैत्याः खड्गशेतिरुदायुधाः कम्बूनां चतुर्शतेन्द्रियान् तु स्वबलैर्वृताः कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममाज्ञया कालकादौर्हृदा मौर्याः कालकेयास्तथा सुरा युद्धाय सज्जान्निर्यान्तु वाक्या त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैर्वशासन निर्जगां महासैन्यसहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यम् अतिभीषणं जयाश्वनैः पूरयामास धरणे गगनान्तरं ततः सिंहो महानादम् अतीव कृतवान् नृप घण्टास्वनेन तन्नादम् अम्बिका चोपबृह्ण्यत धनुर्जा सिंहघण्टानां नादा पूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञेवितानां निनादमुत्सृज्य दैत्यसैन्यैः चतुर्दिशं देवी सिंहस्तथा काली सरोषैः परिवारिता एतस्मिन्नन्तरे भूप विनाशाय सुरद्विषां भवायामरसिंहानामतिवीर्यबलान्विता ब्रह्मेशा गुहविष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकां ययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेव हि चक्रोधुमाययौ हंसयुक्तविमानाग्रे साक्षात् शूद्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणि सा विधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिबलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदा सारङ्ग खड्गहस्ताभ्युपाययौ यज्ञवाराहमतलं रूपं या बिभ्रतो हरे शक्तिः साप्याययौ तत्र वारायीं बिभ्रति तनुं नारसिंहे नृसिंहस्य बिभ्रति सदृशं वपुः प्राप्ता तत्र शटाक्षेप नक्षत्रसंहतेः वज्रहस्ता तथैवेन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिरीशानो देवीशक्तिभिः हन्यन्तामसुरासिंहं प्रत्याह चण्डिकां ततो देवी शरीरात्तु विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा चाह धूम्रजटिलं मीशानमपराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयो ब्रूहि शुम्भं निशुम्भं च दानवावति गर्भितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिता त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छत बलाबले पादथ चेद्भवन्तो युद्धकाङ्क्षणः तदा गच्छतृप्यन्तु मच्छिवाः पिसितेन वा यतो नियुक्तो दौत्येन तया देव्या शिवः स्वयं शिवदूतीति लोकेऽस्मिन् ततः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्याः सर्वाख्यातमहासुरा अमर्षा पूरिता जगमुनि यत्र कात्यायनी स्थिता ततः प्रथमं मे वाग्रेसरसकृष्टविष्टभिः बवर्षुरुद्धतामर्षास्तां देवीमरारयः शाचतान् प्रहितान् बाणान् शूलशक्तिपरश्वधान् चिच्छेदलीलयात्माता धनुर्मुक्तैर्महीषुभिः तस्याकृतस्तथा काली शूलपादविदारितान् खट्वाङ्गपोथितान् सचारीन् कुर्वती विचरत्तदा कमण्डलु जलाक्षेपः हतवीर्यान् हतौजसः ब्रह्माणि चाक्रोच्छत्रून् येनेन स्मधावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान् जघान कौमारे तथा शक्त्यातिकोपना ऐन्द्रीकुलिशपातेन सत्सो दैत्यदानवा
पेतुर्विदारिताः पृथिव्यां रुधिरौघप्रवर्षिणः तुण्डप्रहारविध्वस्ता द्रष्ट्राग्रक्षतवक्षसः वाराहमूर्त्या नपतश्चक्रेण च विदारिताः तुण्डप्रहारविध्वस्ता द्रष्ट्राग्रक्षतवक्षसः वाराहमूर्त्या निपतनश्चक्रेण च विदारिता नखैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् नारसिंही चचाराजौ नादापूर्णदिगम्बरा चण्डाट्टहासैरसुराः शब्दुत्यविदूषिताः पेतुपृथिव्यां पतितान् शतान् च खादाथ सा तदा इति मातृगणं कूर्दं मर्दयन्तं महासुरान् दृष्ट्वा विपाये विविधैर्नैसुर्देवारिसैनिका पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुर रक्तबिन्दुर्यदा भूमौ पतत्स्य शरीरतः समुत्पतति मेदिन्यां तत्प्रमाणस्तदासुरः युधेश गदा पाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्रेषु वज्रेण रक्तबीजमताडयत् कुलिसेनाः तस्याशु बहुशोस्त्रावशोणितं समुत्तस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमा यावन्तः पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमा ते चापि युधोस्तत्र पुरुषा रक्तसम्भवा समं मातृविरतृग्रशस्त्रपातातिभीषणं पुनश्च वज्रपातेन क्षतमशशिरो यदा बवाह रक्तं पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजगानः गदया ताडयामास ऐन्द्रे तं सुरेश्वरं वैष्णवी चक्रभिन्नस्य रुद्रस्त्रावशम्भवे सहस्रशो जगदव्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जगान कौमारी वाराही च तथा शिना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरं स चापि गदयादैत्यः सर्वा एवाहनत् पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्याः हतस्य बहुधा शक्तिशूलादिभिर्भुवि पपाति यो वै रक्तौघस्तेनासञ्छतशो असुरा तैश्चासुरासक्तसम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजुमृत्युत्तमं तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा वाचकालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दोः प्रतीच्छत्वं वक्त्रेणानेन वेगिना भक्षायन्ति चरणनेतोत्पन्नान् महासुरान् एवमेषक्षयं दैत्याक्षीं रक्तो गमिष्यति भक्षमाणास्त्वया चोग्रा नोचुप्सन्ति चापरे इत्युक्त्वा तां ततो देवी शूलेनाभिजगानतं मुखेन काली जगृहे रक्तबीजस्य शोणितं ततो अशाभाजघानाथ गदया तत्र चण्डिकां न चास्य वेदनां चक्रे गदापातोल्पिकामपि तस्याः तस्य देहात् बहुशोस्त्रावशोणितं यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता येस्या रत्नपातान् महसुरा तां च खादात चामुण्डा पपोतस्य च शोणितं देवी शूलेन वज्रेण बाणैरसभिरिष्टभिः जघान रक्तबीजं तं चामुण्डा पीतशोणितं स्वपपात महीपृष्ठे शस्त्रशङ्खसमाहतः निरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलमवापुस्त्रिदशा नृप तेषां मातृगणो जातो नर्तासिंहमदोद्धतः ॐ अष्टमं पुष्पं श्रीजगदम्बार्पणमस्तु।